सञ्जय उवाच। एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्। सञ्जय उवाच। एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्। सञ्जय उवाच। एवमुक्तो हृषीकेशः गुडाकेशेन भारत।